नित्यम् ब्रह्म निराकारं निर्गुणं बोधयेत् परम् भासयन् ब्रह्मभावं यो दीपो േ നി സന്യസി നിത്യ നിർഗുണനാ നിരാക്കാര ബ്രഹ്മനുഗാലവും ജ്യോതി ജ്യോതിളനു ജ്ഞാനുജ്ഞാനീയത്തിവനോ അന്യരനു ജ്ഞാനീയതിരനോ गुरुप्रसादतः स्वात्मन्यात्मारामनिक्षणात् समता मुक्तिमार्येण स्वात्मज्ञानम् प्रवर्तते गुरुवनुग्रहदिन्द आत्मज्ञानवपणदु। आत्मारामनलिविहरिसुतली इन्सि रुत कैवल्यपथवनाश्रयिसुत मुम्बरि वरे निजद सन्न्यासियु मुम्बरि वरे निजदसन्न्यासी आब्रह्मस्तम्भपर्यन्तम् परमात्मस्वरूपकम् स्थावरं जंगमं चैव प्रणमामि जगन्मयम् नान्मुगदा ब्रह्मणि स्तम्भपर्यन्तविहचराचरात्मकवः इलाकवो ब्रह्म स्वरूपवेन्दरिबुदे शिवजन ब्रह्माण्डोदरनाद परशिवगे नमना ब्रह्माण्डोदरनाद परशिवगे नमना वन्देहं सच्चिदानन्दं भीतं जगद्गुरुम् പൂർണം നിരാർഗുണം സ്വാത്മസംസ്ഥിതം പരബ്രഹ്മു ആനന്ദ കൽപ്പതവ ജഗദുരു नित्यनवपूर्णनव निराकार निर्गुणनु हृदयस्थनागिह न ध्यानितुवे हृदयस्थनागिह न ध्यानितुवे परात् परं ध्याये नित्यमानन्दकारकम् हृदया शुद्धस्फटिकसन्निभम् परात् परनु महानन्दकारकनुवागिरुत हृदयाकाशमध्यदली नेलसिर्पनु शुद्ध स्फुद्धस्फटिक दभाति सगुणरूपदीरुवा परब्रह्मनु